प्रेयर्स् बै इन्द्र इन्द्र उवाच विशुद्धसत्वं तव दामशान्तं तपोमयं ध्वस्तरजस्तमस्कं मायामयोऽयं गुणसं प्रवाहो न विद्यते ते ग्रहणानुबन्धः कोटोन तद्धे तव ईश तकृता लोभादयोये बुदलिंग भावा तथामि दण्डम भगवान् विभर्ति धर्मस्य गुत्यै फलने ग्रहय पिता गुरुष्टों जगतामदीशो दुरत्यय काल उपार्थ दण्डह हिताय चेच्छा तनुभिः समीहसे मानं विधुन्वं जगदीशमानिना हेमद्विदज्ञा जगदीशमानिन स्वां वीक्ष्य काले भयमाशु तन्मदं चित्वार्यमार्गं प्रभजन्त्यपस्मया इहा खलानामपि तेऽनुशासनम् ममैश्वर्यमदप्लुतस्य कृतागसस्ते विदुषः प्रभावं क्षन्तुं प्रभोतार्हसि मूढचेतसो मैव पुनर्भून्मतिरीशमे सति तवावतारोऽयमधोक्षजेथ भुवो भराणा जन्मनां चमूपदीनाम भवाय देव भवाय युष्मचरणानुवर्तिनाम् नमस्तुभ्यो भगवते पुरुषाय महात्मने वासुदेवाय कृष्णाय सात्वतां पतये नमः स्वच्छन्दोपात्तदेहाय विशुद्धज्ञानमूर्तये सर्वस्मै सर्वबीजाय सर्वभूतात्मने नमः मयेदौ भगवन् गोष्ठ नाशायासारवायुभिः चेष्टितं विहते यज्ञे मानिना तीव्रमन्युना वयेषानुगृहीतोऽस्मि द्वस्तम्भो मृतोद्यमः ईश्वरौ गुरुमात्मानौ त्वामहं शरणौ गतः हरे कृष्ण हरे कृष्ण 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 हरे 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 राम हरे राम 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 हरे हरे